अथ श्रीवेङ्कटेशस्तोत्रम् क्षेमम् मे कमलापतिर्वितरतु श्रीवेङ्कटाद्रीश्वरः कारुण्यामृतवारिधिस्त्रिजगताम् क्षेमम् करो वत्सलः श्रीमद्भाष्यकृता सुबोधनिधिना रामानुजस्वामिना भक्त्या दत्तपरत्वचिह्नविलसद्बाहुर्महावैभवः रेखारूपमनोज्ञदिव्यकलश श्रीपाञ्चजन्यध्वज ज्ञानाब्जाङ्कुशकल्पचक्रविलसत्पादारविन्दद्वयम् लक्ष्मीदिव्यपदाम्बुजातयुगळी जाज्वल्यमानोल्लसत् लाक्षालक्षितभक्षसम् सुशरणम् श्रीवेङ्कटेशम् भजे सद्यो जातमनोज्ञपल्लवलसत्पाण्यम्बुजाभ्याम् रमा बिभ्राणौ सभयम् तु यस्य चरणौ संवाहने विक्लमम् शीघ्रम् किञ्च सरोरुहारुणतलौ मञ्जीरभूषोज्ज्वलौ तम् देवम् श्रितपारिजातमतुलम् श्रीवेङ्कटेशम् भजे ब्रह्मेशादिकिरीटकोटिघटितप्रत्यग्रनानाविध श्रीमद्रत्नमः प्ररोहणिकरैर्नीराजितः श्रीपदम् आनन्दाख्यविमानदिव्यनिलये लक्ष्म्या सह क्रीडितम् साक्षान्मन्मथमन्मथम् गुणनिधिम् श्रीवेङ्कटेशम् भजे श्रीपादौ चरणागतैः प्रथमतो यस्यावगाह्यौ जनैः वेदीप्रावमृतायिता विवशिशोर्मातुस्तनौ श्रीपतेः गोत्रायाम् विपिने वृषाद्रिशिखरे चित्तेऽप्यनन्यात्मना वेदान्ते सममाहितौ तमतुलम् श्रीवेङ्कटेशम् भजे अत्यन्तप्रियदर्शनम् कमलया प्रारूढवक्षस्थलम् नानाभूषणभूषितम् प्रविलसत्पीताम्बरप्रोज्ज्वलम् सर्वाभीष्टवरप्रदम् प्रणवताम् जाज्वल्यमानप्रभम् बालार्कोज्ज्वलदिव्यरत्नमकुटम् श्रीवेङ्कटेशम् भजे अम्बोजामृतसिन्धुजातकलशप्रस्पर्धि दिव्याननम् शुभ्रो सुन्दरमध्यचन्द्रविलसत्फालम् मनोज्ञस्मितम् आकर्णायतलोचनम् मणिमय श्रीहारभूषोज्ज्वलम् श्रीवत्साङ्गितवक्षसम् श्रितनिधिम् श्रीवेङ्कटेशम् भजे सर्वज्ञम् कलिकल्मषघ्नममलम् लक्ष्मीनिवासोरसम् शक्तम् सन्नतवत्सलम् विधिमुखैर्देवैर्सदा वन्दितम् संसारार्णवतारकाङ्घ्रियुगलम् गन्धर्पकोटिप्रभम् षाड्गुण्यात्मकदिव्यमङ्गलतनम् श्रीवेङ्कटेशम् भजे अन्धः पश्यति दुःखिणस्तु सुखिनो मोकः प्रवक्तिस्फुटम् पङ्गुर्धावति वेगतस्तु लभते वन्ध्या च भव्यम् सुतम् आर्ताश्चापि निरामयास्तु बधिरा शृण्वन्ति सम्यक् ततो यस्यानुग्रहवैभवेन विमलम् श्रीवेङ्कटेशम् भजे भक्ताभीष्टदभाष्यकारगुरुणा दत्ताब्जचक्रोज्ज्वलत् बाहुम् भक्तजनानुभाव्यमनिशम् नीलाम्बुदश्यामलम् सर्वाधीश्वरता प्रकाशकरसन्मुक्ता किरीटोज्ज्वलम् राकाचन्द्रमुखम् दयागुणनिधिम् श्रीवेङ्कटेशम् भजे लक्ष्मीगेहभुजान्तरम् कलियुगप्रत्यक्षनारायणम् सत्यानन्दचिदात्मकम् परिणुतम् पञ्चाननाद्यैर्बुधैः श्रीशेषाचलशृङ्गमङ्गलमहाभूषायुतः श्रीपदम् सर्वेषाम् जगतामभीष्टवरदम् श्रीवेङ्कटेशम् भजे सर्वेषाम् सुहृदम् सुशीलमनघम् श्रीमङ्गलाशासनम् पूर्वद्भिः परिशुद्धमानसयुतैः श्रीवैष्णवैः संवृतम् बिम्बाभाधरमुद्यदिन्दुवदनम् कर्णान्तलोलेक्षणम् श्रीमद्दिव्यललाटपट्टतिलकम् श्रीवेङ्कटेशम् भजे कौशेयपुष्पितकटीतटमम्बुजाक्षम् कान्ताकुजाम्बुरुहकुड्मललोलदृष्टिम् कन्दर्पदर्पहर सुन्दरदिव्यमूर्तिम् श्रीवेङ्कटेशमगतिः शरणम् प्रपद्ये आपादमौलिमभिजातमनोहराङ्गम् आदित्यकोटिकिरणोज्ज्वलहेतिराजम् आताम्रदिव्यमधुराधरपल्लवम् च श्रीवेङ्कटेशमगतिः शरणम् प्रपद्ये दिव्यैर्गन्धिकरोपमैर्मृदुधरैः सुस्निग्धवर्णैः शुभैः
नानाभूषणभूषितैः शुभनकैः कल्याणरेखाञ्चितैः मृत्तैर्जाकिणकर्कशैरभयदैः पीनैश्चतुर्भिः सताम् श्रीमद्बाहुभिरायतैर्विलसितम् श्रीवेङ्कटेशम् भजे गातारम् किल सम्पदाम् स्वचरणद्वन्द्वाश्रितानाम् सताम् दैत्यानाम् तु निघादितम् त्रिजगताम् नाथम् महावत्सलम् सिंहस्कन्धमनेकरत्नरचितः श्रीहारवक्षस्थलम् श्रीमत्पुण्ड्रललल्ललाटफलकम् श्रीवेङ्कटेशम् भजे लक्ष्मीनिवासनिखिलाश्रितलोकबन्धो वैकुण्ठनाथनिरवद्यगुणैकसिन्धो श्रीवेङ्कटेश भुवि विश्रुतदिव्यकीर्ते पाहि प्रपन्नमगतिम् शरणागतम् माम् वरगुणमणिसिन्धुर्वत्सल श्रीनिवासः कलशजलधिकन्या प्राणनाथो दयालुः मणिवरमणिभूषा वत्सजाज्वल्यमानो वितरतु मम सौख्यम् वेङ्कटेशो मुकुन्दः कनकमयकिरीटो दिव्यलावण्यसिन्धुः प्रणतवरदबन्धुः पद्मपत्रायताक्षः सुलभचरणयुग्मः स्वाश्रितानाम् कृपालुः वितरतु मम सौख्यम् वेङ्कटेशो मुकुन्दः मरतकगिरिमूर्तिर्मङ्गलानाम् निवासः स्फटिकमकुटमूर्धा पीतकौशेयवासः कनकवलयभूषा प्रोज्ज्वलद्दिव्यबाहुः वितरतु मम सौख्यम् वेङ्कटेशो मुकुन्दः सरसिजमुखपाणिः सर्वलोकैकनाथः विकचकमलनेत्रः श्यामलः कोमलाङ्गः जलजचरणयुग्मः श्रीनिवासो दयालुः वितरतु मम सौख्यम् वेङ्कटेशो मुकुन्दः विधिविबुधनियन्ता विश्वभक्तार्तिहन्ता विनतविविधजातिक्षेमकल्याणमन्ता विमलमधुरमन्दस्मेरदिव्याननाब्जो वितरतु मम सौख्यम् वेङ्कटेशो मुकुन्दः अत्यर्कानलदीप्तमुत्तमपदम् वैकुण्ठमद्यद्भुतम् त्यक्त्वानुग्रहकाम्यया प्रणमताम् लक्ष्म्या सह क्रीडितः श्रीमद्वेङ्कटभूधरे मणिगणैर्नानाविधैर्धातुभिः वेदीप्ते भगवान् ममास्तु गुणवान् क्षेमङ्करः सर्वदा भक्तानाम् दोषभोग्यप्रवरगुणनिधिर्मङ्गलानाम् निवासः विख्यातः सर्वधाता सरसजनयनो वेदवेदान्तवेद्यः शेषाद्रौ शेषतल्पे जलधितनयया सार्धमिन्दीवराक्ष्या क्रीडन् देवाधिराजो मम तु वितरतान् मङ्गलम् श्रीनिवासः विधिशिवविबुधेन्द्रप्राणिरक्षैकदीक्षो विविधकलिनिहन्ता वत्सलः स्वाश्रितेषु श्रुतहृदयनिवासः शीलवान् पङ्कजाक्षो विलसतु मम चित्ते वेङ्कटेशो मुकुन्दः मरतकमणिरत्नस्फाटिकच्छन्न दिव्य प्रवरकनकभूषा भूषितः संश्रितार्थम् नयनसुभगदिव्यः श्यामकल्याणगात्रो विलसतु मम चित्ते वेङ्कटेशो मुकुन्दः वरदनिखिलबन्धो क्षान्तिसौशील्यसिन्धो कमलनयन विष्णो शङ्खचक्रासिपाणे दिवि भुवि मम बन्धो श्रीपते वेङ्कटेश श्रितजनशुभकल्प श्रीनिधेन्द्रायुदासम् दिवि भुवि मम सौख्यम् सम्प्रयच्छ प्रयच्छ श्रुतिशिरसि विदीप्त श्रीनिधे वेङ्कटेश चलमतिमविनीतम् माम् च कन्दर्पवश्यम् तव किल दयनीयम् पाहि पाहि प्रसीद कलौ लोकनाथ प्रशस्त प्रशस्त प्रियम् वेङ्कटेश प्रयच्छ प्रयच्छ हरे दीनबन्धो प्रसीद प्रसीद सदा वेङ्कटेशम् स्मरामि स्मरामि स्वामि पुष्करिणीतीरे श्रीमद्वेङ्कटभूधरे वसते रमया सार्धम् वेङ्कटेशाय मङ्गलम्।